नमो नमः। अद्य भवतां पुनः सर्वेषां ज्योतिषशास्त्राणुरागिणां श्रोतृवर्गाणाम् अध्येतृवर्गाणां क्षात्राणां श्रोतृवर्गाणाम् अस्यां ज्योतिषगणितविषयस्य ई पाठशालायां हार्दिकं स्वागतम् अभिनन्दनं च वर्तते। अद्य वयं ज्योतिषगणितविषयस्य प्रथमे पत्रे षड्विंशतितमे पाठे ग्रासस्थित्यादीनां च साधनम् इति विषयम् अधिकृत्य किञ्चित् पठिष्यामः। निर्धारितः ग्रन्थः वर्तते ग्रहलाघवः। जानन्ति भवन्तः सिद्धान्तज्योतिषस्य सन्ति त्रयः स्कन्धाः। तेषु त्रिषु स्कन्धेषु करणस्कन्धः सिद्धान्तस्कन्धान्तर्गतो भवति। अतः सिद्धान्तस्य यस्यां परम्परायां ग्रहगणितसाधनं गणितीयरीत्या विधीयते सा परम्परा करणपरम्परा वर्तते। अतः ग्रहलाघवे करणपद्धत्या एव सर्वेषां गणितीयविषयाणां साधनं कृतं वर्तते। अतः यादृशानां चापज्या गणितीयप्रपञ्चानां विचारः सिद्धान्तग्रन्थे वर्तते तस्य पल्लवनम् अत्र ग्रहलाघवे आचार्येन न कृतमस्ति। अतः सरलरीत्या सर्वेषां विषयाणां चर्चा अत्र वर्तते। तत्र ग्रासस्थित्यादीनां च साधनम् इति विषयमधिकृत्य अस्य पाठस्य रचनायाः सन्ति कानिचन विशिष्टानि उद्देश्यानि। अस्य पाठस्य प्रमुखमुद्देश्यमस्ति यत् ग्रहणकाले ग्रासस्य स्वरूपं महत्त्वं च अवबोधने छात्राः दक्षाः भविष्यन्ति। ग्रासज्ञाने छात्रेषु नैपुण्यता समागमिष्यति। ग्रहलाघवीयग्रहणस्य स्थित्यादिज्ञानं सम्यक्तया भविष्यति। ग्रासस्थित्यात्यादिगणितीयविधानमपि छात्रैः ज्ञातुं शक्यते। अन्यसिद्धान्तग्रन्थानुसारेणापि ग्रासस्थित्यादीनां स्वरूपम् अस्माभिः ज्ञातुं शक्यते। भूमित्राणि, जानन्ति भवन्तः ग्रहणं ज्योतिषशास्त्रस्य महत्त्वपूर्णः विषयः वर्तते। तस्मिन् ग्रहणे एकः छाद्यः अपरः छादकः छाद्यबिम्बं छादकबिम्बेन यावान् ग्रस्यति तावान् ग्रासः, किञ्च ग्रहणात् स्पर्शकालात् समारभ्य मोक्षकालपर्यन्तं यावन्मितः कालः भवति असौ स्थितिकालः उच्यते। अतः ग्रासस्थित्योः आनयनं ग्रहणप्रसङ्गे मुख्यतया विधीयते। उभयेपि प्रकरणे महत्त्वपूर्णे वर्तते। ज्योतिषशास्त्रस्य सिद्धान्तस्कन्धे ग्रहणज्ञानान्तर्गते ग्रासस्थित्यादिज्ञानम् अस्माभिः भवति। ग्रहणे छादकबिम्बेन छाद्यबिम्बस्य यावान् भागः अदृश्यः भवति सैव ग्राससंज्ञकः। अस्य ग्रासस्य पर्यायः वर्तते छन्नसंज्ञकः। यावान् मितः ग्रस्यते असौ ग्रासः। ग्रासशब्देन सामान्यतया मध्यग्रहणकालिकग्रास एव अवबोध्यते। परन्तु अस्माभिः सम्पूर्णग्रहणस्य ग्रासः अथवा इष्टकालिग्रासः किमपि ज्ञातुं शक्यते। आनयनप्रसङ्गे चन्द्रग्रहणे पूर्णिमान्तकालिकचन्द्रशरः छाद्यछादकयोः भूभाचन्द्रबिम्बयोः मानैक्यार्धात् विशोधनेन यल्लभ्यते स ग्रासंज्ञकः भवति। सूर्यग्रहणे च अमान्तकालिकाश्चन्द्रशरः छाद्यछादकयोः सूर्यचन्द्रबिम्बयोः मानैक्यार्धात् विशोध्य यद् अवाप्यते स ग्रासंज्ञकः भवति। परन्तु यदा ग्राह्यग्राहकबिम्बयोः मानैक्यार्धात् तदा शरस्याधिक्यात् ग्राससम्भवो न भवति, अर्थात् तदा ग्रहणाभावः इति। एवञ्च छाद्यबिम्बनाम् अर्थात् चन्द्रग्रहणे चन्द्रबिम्बात् सूर्यग्रहणे सूर्यबिम्बाच्च समागत ग्रासमानम् अधिकं स्यात् तदा सर्वग्रहणं खग्रासग्रहणं वा इति। अन्यथा ग्राह्यमानात् अल्पे ग्रासमाने न्यूनं खण्डग्रहणं भवति इति नियमः वर्तते। अतः ग्रहणस्य भवन्ति चत्वारो भेदाः। प्रथमस्तावत् खण्डग्रहणं, द्वितीयस्तावत् सर्वग्रहणं, तृतीयस्तावत् वलयग्रहणं, चतुर्थस्तावत् खग्रासग्रहणं। सैद्धान्तिकदृष्ट्या चन्द्रग्रहणस्य मध्यकाले पूर्णिमान्ते भूभाचन्द्रबिम्बौ राश्यादिभिस्तुल्यौ भवतः। परन्तु भूभायाः स्थितिः क्रान्तिवृत्ते, चन्द्रस्य च स्थितिः स्वविमण्डले क्रान्तिवृत्तात् शरतुल्यान्तरे भवति। अतः भूभाकेन्द्रं
ಶರಮೂಲೆ ಚಂದ್ರಕೇಂದ್ರಂ ಚ ಶರಾಗ್ರಬಿಂದೌ ತಿಷ್ಠತಿ. ಅತಶ್ಚಾದ್ಯ ಛಾದಕ ಬಿಂಬಯೋಃ ಭೂಭಾ ಚಂದ್ರಯೋಃ ಬಿಂಬಯೋಗಾರ್ಥಾತ್ ಅಲ್ಪೇಶರೆ ಅಸ್ಮಾಭಿಃ ತಸ್ಯ ಚಂದ್ರಗ್ರಹಣಸ್ಯ ಸಂಭಾವನಾ ತಥಾ ಚ ತಯೋಃ ಬಿಂಬಯೋಗಾರ್ಥಾತ್ ಛಾದ್ಯ ಛಾದಕಯೋಃ ಕೇಂದ್ರಾಂತರ ರೂಪಂ ಚಂದ್ರಸ್ಯ ಶರಂ ವಿಶೋಧ್ಯ ಪ್ರಾಪ್ತ ಶೇಷಮಿತಂ ಚಂದ್ರಪಿಂಡಸ್ಯ ಗ್ರಹಣಂ ಗ್ರಾಸೋ ವಾ ಭವತಿ. ಏವಮೇವ ಸೂರ್ಯಗ್ರಹಣೇ ಅಮಾಂತಕಾಲಿಕೌ ರವಿಂದು ರಾಶ್ಯಾದಿಭಿಸ್ತುಲ್ಯೌ ಏಕಕದಂಬ ಪ್ರೋತಗತೌ ಚ ಭವತಃ. ಪರಂತು ಅತ್ರ ಛಾದ್ಯಃ ಸೂರ್ಯಃ ಕ್ರಾಂತಿವೃತ್ತೇ ಛಾದಕಃ ಚಂದ್ರಃ ಸ್ವವಿಮಂಡಲೇ ಕ್ರಾಂತಿವೃತ್ತಾಪೇಕ್ಷಯಾ ಚಂದ್ರಶರತುಲ್ಯಾಂತರೇ ತಿಷ್ಠತಿ. ಅತಃ ಕ್ರಾಂತಿವೃತ್ತಾದೇವ ಶರಸ್ಯ ಪ್ರತಿವೃತ್ತವಶಾದೇವ ಶರಮೂಲೆ ಛಾದ್ಯಕೇಂದ್ರಂ ಅರ್ಥಾತ್ ರವಿಕೇಂದ್ರಂ ಶರಾಗ್ರೇ ಚ ಛಾದಕಕೇಂದ್ರಂ ಅರ್ಥಾತ್ ಚಂದ್ರಕೇಂದ್ರಂ ಭವತಿ. ಯೇನ ಸೂರ್ಯಚಂದ್ರಯೋಃ ಮಾನೈಕ್ಯಾರ್ಧಾತ್ ಚಂದ್ರಶರಂ ವಿಶೋಧ್ಯ ಶೇಷಮಿತಃ ಗ್ರಾಸಃ ಅಸ್ಮಾಭಿಃ ಜ್ಞಾತುಂ ಶಕ್ಯತೆ. ಅತಏವ ಗ್ರಹಲಾಘವಕಾರೇಣ ಗಣೇಶದೈವಜ್ಞೇನ ಸ್ವಕೀಕೃತೌ ತತ್ರ ಉಕ್ತಂ ವರ್ತತೆ ಯತ್ ಛಾದಯತ್ಯರ್ಕಮೆಂದುಂ ವಿಧುಂ ಭೂಮಿಭಾ ಛಾದಕಛಾದ್ಯಮಾನೈಕ್ಯ ಖಂಡಂ ಕುರು ತಚ್ಛರೋಣಂ ಭವೇತ್ ಛನ್ನಮೇತದ್ಯದಾ ಗ್ರಾಹ್ಯಹೀನಾವಶಿಷ್ಟಂ ತು ಖ ಛನ್ನಕಂ. ಅರ್ಥಾತ್ ಇಂದುಃ ಅರ್ಕಂ ಛಾದಯತಿ ಭೂಮಿಭಾ ವಿಧುಂ ಛಾದಯತಿ ಛಾದಕಛಾದ್ಯಮಾನೈಕ್ಯಖಂಡಂ ಕುರು ತಚ್ಛರೋಣಂ ಛನ್ನಂ ಭವೇತ್. ಯದಾ ತು ಏತತ್ ಗ್ರಾಹ್ಯಹೀನಾವಶಿಷ್ಟಕಂ ಖಚ್ಛನ್ನಕಂ ಭವೇತ್ ತದಾನೀಂ ಅಸ್ಮಾಭಿಃ ಗ್ರಾಸಮಾನಂ ಸಾಧ್ಯತೆ. ಅರ್ಕಂ ನಾಮ ಸೂರ್ಯಃ ಸೂರ್ಯಃ ಸೂರ್ಯಂ ಇಂದುಃ ಚಂದ್ರಃ ಛಾದಯತಿ ವಿಧುಂ ಚಂದ್ರಂ ಭೂಮಿಭಾ ಭೂಭಾ ಛಾದಯತಿ ಛಾದಕಛಾದ್ಯಮಾನೈಕ್ಯಖಂಡಂ ಇತ್ಯುಕ್ತೆ ಛಾದಕಛಾದ್ಯಬಿಂಬಯೋಗದಲಂ ಕುರು ಅರ್ಥಾತ್ ನಿಧಾಯ ಬಾಣಹೀನಂ ತಚ್ಛಾದಕಛಾದ್ಯಬಿಂಬೈಕ್ಯಾರ್ಧಂ ಛನ್ನಂ ಗ್ರಾಸ ಪ್ರಮಾಣಂ ಭವತಿ. ಗ್ರಾಹ್ಯಹೀನಾವಶಿಷ್ಟಂ ಛಾದ್ಯಬಿಂಬರಹಿತ ಶೇಷಂ ಛನ್ನಂ ಖಚ್ಛನ್ನಕಂ ಖಗ್ರಾಸಮಾನಂ ಭವತಿ. ಇದಮಸ್ಮಭಿ ಧ್ಯಾತವ್ಯಂ ಯತ್ ಸೂರ್ಯಗ್ರಹಣೇ ಛಾದ್ಯಃ ಸೂರ್ಯಃ ಛಾದಕಃ ಚಂದ್ರಃ ಭವತಿ ಚಂದ್ರಗ್ರಹಣೇ ಛಾದ್ಯಶ್ಚಂದ್ರಃ ಛಾದಿಕಾ ಭೂಭಾ ಭವತಿ. ಸೂರ್ಯಗ್ರಹಣೇ ಸೂರ್ಯಸ್ಥ ಸ್ಥಿತಿ ಉಪರಿ ವರ್ತತೆ ಚಂದ್ರಸ್ಯ ಸ್ಥಿತಿ ಅಧಃ ವರ್ತತೆ. ಅತಃ ಉಪರಸ್ಥಿತಸ್ಯ ಸೂರ್ಯಸ್ಯ ಗ್ರಹಣಂ ಅಧಸ್ಥಿತೇನ ಚಂದ್ರೇಣ ಅಧೋಭಾಗಾತ್ ವಿಧೀಯತೆ. ಸೂರ್ಯಸ್ಯ ಗತಿಃ ನ್ಯೂನ ಚಂದ್ರಸ್ಯ ಗತಿಃ ಅಧಿಕ ಅತಃ ಪೂರ್ವಾಭಿಮುಖೋ ಗಚ್ಚನ್ ಸೂರ್ಯಃ ಯದಾ ಪೂರ್ವಾಭಿಮುಖೇನ ಗಚ್ಚತ ಚಂದ್ರೇಣ ಆಚ್ಛಾದ್ಯತೆ ತದಾನಿಂ ಗ್ರಹಣಯೋಗಃ ಭವತಿ. ಛಾದಯಿತುಂ ಯೋಗ್ಯಃ ಸ ಛಾದ್ಯಃ ಛಾದಯತಿ ಸ ಛಾದಕಃ ಛಾದಕಛಾದ್ಯಯೋಶ್ಚ ಬಿಂಬಯೋಃ ಮಾನಯೋಃ ಐಕ್ಯಂ ತಸ್ಯ ಖಂಡಂ ಅರ್ಧಂ ಕಾರ್ಯಂ ಇತಿ ಅರ್ಥಃ ವರ್ತತೆ. ಚಂದ್ರಗ್ರಹಣೇ ಛಾದಕಃ ಭೂಭಾ ಛಾದ್ಯಶ್ಚಂದ್ರಃ ತಯೋಃ ಬಿಂಬಯೋಗಾರ್ಧಂ ಚಂದ್ರಗ್ರಹಣೇ ಮಾನೈಕ್ಯಖಂಡಂ ಭವತಿ. ತನ್ಮಾನೈಕ್ಯಖಂಡಂ ಪೂರ್ವೋಕ್ತೇನ ಅಂಗುಲಾದ್ಯೇನ ಶರೇಣ ರಹಿತಂ ಕಾರ್ಯಂ ಯದ್ ಅವಶಿಷ್ಟಂ ತಚ್ಛನ್ನ ಮಂಗುಲಾದಿರ್ಗ್ರಾಸಃ ಸ್ಯಾತ್. ಯದಾ ಮಾನೈಕ್ಯಖಂಡಾಕ್ಷರೋ ನ ಶುದ್ಧ್ಯತಿ ತದಾ ಗ್ರಹಣಂ ನಾಸ್ತೀತ್ಯರ್ಥಃ. ಏತಚ್ಛನ್ನಂ ಗ್ರಾಹ್ಯಬಿಂಬೇನ ಹೀನಂ ಕೃತ್ವಾ ಅವಶಿಷ್ಟಂ ಯತ್ಖಂಡಂ ತತ್ ಖಚ್ಛನ್ನಕಂ ಭವತಿ ತಸ್ಮಿನ್ ಖಗ್ರಾಸಃ ಭವತಿ. ಅತಃ ಚಂದ್ರಗ್ರಹಣೇ ಗ್ರಾಹ್ಯಂ ಚಂದ್ರಬಿಂಬಂ ಸೂರ್ಯಗ್ರಹಣೇ ಸೂರ್ಯಬಿಂಬಂ. ಅತ್ರ ಇದಂ ಅಸ್ಮಾಭಿಃ ವಿಚಾರಣೀಯಂ ವರ್ತತೆ ಯತ್ ಚಂದ್ರಗ್ರಹಣೇ ಯಾಚ್ಛಾದಿಕಾ ಭೂಭಾ ವರ್ತತೆ ತಸ್ಯಾಃ ಏವ ಭೂಭಾಯಾಃ ಸಂಜ್ಞಾ ರಾಹುರೂಪಾ ಕೃತಾ ವರ್ತತೆ ಸಿದ್ಧಾಂತ ಶಿರೋಮಣಿ ಆಚಾರ್ಯೇಣ ಭಾಸ್ಕರೇಣ. ತದ್ವಿಷಯೇ ಪ್ರೋಕ್ತಂ ತೈಃ ಯತ್ ರಾಹು ಕುಭಾ ಮಂಡಲಗಃ ಶಶಾಂಕಃ ಶಶಾಂಕಗಶ್ಚಾದಯತೀನ ಬಿಂಬಂ ತಮೋಮಯಃ ಸಂಭುವರ ಪ್ರದಾನಾತ್ ಸರ್ವಾಗಮಾನಾಮ ವಿರುದ್ಧಮೇತತ್. ಅತಃ ಚಂದ್ರ ಸೂರ್ಯಯೋಃ ಗ್ರಾಹ್ಯಗ್ರಾಹಕಯೋಃ ನಿರ್ಣಯಃ ಅಸ್ಮಾಭಿಃ ಆದೌ ವಿಧಾಯ ತಾತ್ಕಾಲಿಕಃ ಚಂದ್ರಃ ತಾತ್ಕಾಲಿಕಃ ಸೂರ್ಯಃ ತಾತ್ಕಾಲಿಕಃ ಶರಃ ಏತೇ ಸರ್ವೇಷಾಂ ವಿಷಯಾನಾಂ ಜ್ಞಾನಂ ಯದಾ ಭವತಿ ತದಾನೀಂ ಏವ ಚಂದ್ರಗ್ರಹಣಸ್ಯ ಸೂರ್ಯಗ್ರಹಣಸ್ಯ ವಾ ಸ್ಥಿತಿಃ ಸಮುತ್ಪದ್ಯತೆ. ಅತಃ ಸೂರ್ಯಗ್ರಹಣೇ ಸೂರ್ಯಬಿಂಬಂ ಚಂದ್ರಗ್ರಹಣೇ ಚಂದ್ರಬಿಂಬಂ ಗ್ರಾಹ್ಯಂ ಭವತಿ. ಅತಃ ಆದೌ ತಯೋಃ ಏವ ಸಾಧನಂ ವಿಧತ್ತಂ ವರ್ತತೆ. ಯಥಾ ಸೂರ್ಯಸಿದ್ಧಾಂತೇ ಪ್ರೋಕ್ತಂ ಅಸ್ತಿ ಯತ್ ಕಯಾ ರೀತ್ಯಾ ಕರ್ತವ್ಯಂ
ततः प्राक् अस्मिन् अध्याये सन्ति कानिचन पारिभाषिकपदानि, तेषां पदानां ज्ञानम् अस्माभिः आदौ एव कर्तव्यं। यथा ग्रासः, सामान्यलोके ग्रासशब्दस्य कश्चन भिन्नः अर्थः भवति, परन्तु ग्रहणे छादकबिम्बेन छाद्यबिम्बस्य यावान् भागः अदृश्यः भवति सैव ग्राहसंज्ञकः। अर्थात् ग्रहणप्रदेशः ग्रहणभागः उत वा ग्रहण अंशः ग्रासः इति वक्तुं शक्यते। पर्वकालः इत्युक्ते ग्रहणकालः, पर्वः इत्युक्ते पूर्णिमा वर्तते, पर्वः इत्युक्ते अमा वर्तते, अतः पूर्णिमायाः कालः अमायाः कालः ग्रहणकालः। किञ्च अमायां शराभावे उत वा पूर्णिमायां शराभावे उभौ अपि कालौ पर्वकालौ कथ्येते। छाद्यः ग्रहणे छादयितुं योग्यः स छाद्यः, यथा चन्द्रग्रहणे चन्द्रः छाद्यः, सूर्यग्रहणे सूर्यः छादकः, छादकः यः छादयति असौ छादकः, चन्द्रग्रहणे भूभा छादिका भवति, किञ्च सूर्यग्रहणे छादकः चन्द्रः भवति। शरः, शरः नाम प्रत्येकस्य ग्रहस्य स्वस्वविमण्डलस्य क्रान्तिवृत्तात् उत्तरे दक्षिणे वा यादृशी स्थितिः वर्तते तस्य अन्तरं नाम शरः। अतः रविः क्रान्तिवृत्ते भ्रमति, चन्द्रः क्रान्तिवृत्तात् उत्तरे दक्षिणे वा स्वविमण्डले भ्रमति, तयोः अन्तरमेव कदम्बप्रोतवृत्ते शरः भवति। एतेषां पारिभाषिकपदानां यदि ज्ञानं मनसि वर्तते तर्हि अस्य पाठस्य पठने ये केचन क्लिष्टाः शब्दाः भविष्यन्ति तेषां ज्ञानं भवद्भिः कर्तुं शक्यते। ग्रासानयन विषये सूर्यसिद्धान्ते एका सरला पद्धतिः सामान्यग्रासरीत्या वर्णिता वर्तते। ग्रासस्य साधनं द्विधा अस्माभिः कर्तुं शक्यते, एकं तावत् परमग्रासस्य मानम्, अपरं तावत् अभीष्टकालिकस्य ग्रासस्य मानम्। आदौ तावत् सम्पूर्णग्रासस्य मानं कया रीत्या कर्तव्यम् इति विषये प्रोक्तं वर्तते सूर्यसिद्धान्ते भगवता सूर्येण, तात्कालिकेन्दुविक्षेपं छाद्यछादकमानयोः योगार्थात् प्रोज्ययच्छेषं तावच्छन्नं तदुच्यते। ग्राह्यमानाधिके तस्मिन् सकलं न्यूनमन्यथा योगार्थादधिके न स्यात् विक्षेपे ग्राससंभवः। अर्थात् चन्द्रग्रहणे चन्द्रभूभाबिम्बप्रमाणयोः, सूर्यग्रहणे सूर्यचन्द्रमसोः बिम्बप्रमाणयोः योगार्थात् विशोध्य यत् शेषं तावन्मितं चन्द्रस्य सूर्यस्य वा ग्रासमानमुच्यते। तस्मिन् ग्रासमाने ग्राह्यमानाधिके चन्द्रग्रहणे चन्द्रबिम्बप्रमाणात्, सूर्यग्रहणे सूर्यबिम्बप्रमाणात् अधिके सति सकलं चन्द्रस्य सूर्यस्य वा सर्वग्रहणं भवति। अन्यथा अर्थात् ग्रासमाने ग्रहयुवानात् अल्पे सति चन्द्रस्य न्यूनम् अल्पं ग्रहणं भवति। स्थितिः इति पदस्य कोऽर्थः, यतोहि स्थितिज्ञानं स्थिति इति विषयः ग्रहणप्रसङ्गे महत्त्वपूर्णः वर्तते। सरलया ग्रहणे ग्राह्यग्राहकयोः स्पर्शकालान् मोक्षकालपर्यन्तं कालः स्थितिसंज्ञकः भवति। अतः स्पर्शकालात् मध्यग्रहणं यावत् स्पार्शिकं स्थित्यर्थं, मध्यग्रहणात् मोक्षिकं यावत् मोक्षिकं स्थित्यर्थं भवति। अतः स्थितेः भेदद्वयं वर्तते। एवं सर्वग्रहणे सम्मीलनकालात् उन्मीलनकालान्तं विमर्दसंज्ञः, तेन सम्मीलनकालान् मध्यग्रहणान्तं स्पार्शिकं विमर्दं, मध्यग्रहणात् उन्मीलनान्तं मोक्षिकं विमर्दार्थं तावत् स्थितिविमर्धार्थयोः परिभाषा सिद्धान्तग्रन्थेषु प्रतिपादिता वर्तते। ग्रहलाघवे स्थितिमर्दकालज्ञानाय का रीतिः इति मूलश्लोके ज्ञातुं शक्यते। तत्र प्रोक्तमस्ति, मानैक्यखण्डमिषुना सहितं दशघ्नं छन्नाहतं पदमतः स्वरशांशहीनं, ग्लौबिम्बहृत्स्थितिरियं घटिकादिका स्यान् मर्दं तथा तनुदलान्तरखग्रहाभ्याम्। अर्थात् इषुना सहितं मानैक्यखण्डं दशघ्नं छन्नाहतम् अतः पदं स्वरशांशहीनं ग्लौबिम्बहृत् इयं घटिकादिका स्थितिः स्यात् तथा तनुदलान्तरखग्रहाभ्यां मर्दं स्यात्। इषुना बाणेन सहितं युक्तं दशघ्नं दशगुणं मानैक्यखण्डं छाद्यछादकबिम्बयोगार्धं छन्नाहतं ग्रासगुणितम् अतः अस्मात् पदं मूलं स्वरशांशहीनं निजषष्ठांशोनं ग्लौबिम्बहृत् चन्द्रबिम्बभक्तम्
इयं लब्धिः घटिकादिका नाडीमुखः स्थितिः अस्माभिः लभ्यते। तथा तनुदलान्तरखग्रहाभ्यां छाद्यछादकबिम्बान्तरखग्रासाभ्यां मर्दं मर्दकालम् अस्माभिः ज्ञातुं शक्यते। अथ च सूर्यसिद्धान्तेऽपि स्थितिकालविषये स्पष्टतया प्रोक्तमस्ति चन्द्रग्रहणप्रसङ्गे भगवता सूर्येण यद्ग्राह्यग्राहकसंयोगवियोगौ दलितौ पृथक् विक्षेपवर्गहीनाभ्यां तद्वर्गाभ्याम् उभे पदे षष्ट्या सङ्गुण्यसूर्येन्द्वोः भुक्त्यन्तरविभाजिते स्यातां स्थितिविमर्दार्धे नाडिकादिफले तयोः। अर्थात् ग्राह्यग्राहकयोः चन्द्रग्रहणे चन्द्रभूभाबिम्बयोः रविग्रहणे रविचन्द्रबिम्बयोः संयोगवियोगौ योगोन्तरञ्च पृथक् पृथक् दलितौ अर्धितौ कार्यौ ततः विक्षेपवर्गहीनाभ्यां शरस्य वर्गेण रहिताभ्यां तयोः वर्गाभ्याम् उभे ये द्वे पदे मूले ते पृथक् पृथक् षष्ट्या सङ्गुण्य सूर्येन्द्वोः सूर्यचन्द्रयोः भुक्त्यन्तरेण स्पष्टगत्यन्तरेण विभाजिते भक्ते तदा तयोः नाडिकादिफले घट्याद्यौ लब्धी ये ते क्रमेण स्थितिविमर्दार्धे घट्यादिकं स्थित्यर्थं विमर्धार्धञ्च भवेताम् इति नियमः वर्तते। तत्र गणितीयरीत्या यदि तस्य विचारः विधीयते तर्हि चन्द्रग्रहणे कल्प्यते छादकः भूभासरूपः, बिम्बस्य मानं किञ्चित् कल्प्यते, तदनन्तरं बिम्बस्य मानं शरस्य मानम् अस्माकं पार्श्वे वर्तते। अत्र गणितीयरीत्या सर्वप्रथमं छाद्यछादकबिम्बयोः योगः क्रियते, तस्य योगस्य यन्मानं समायाति तस्य अर्धं करणेन अस्माभिः शरः लभ्यते, इमे शरः विशोधनेन ग्रासमानम् अस्माभिः प्राप्यते। अत्र ग्रासमानं छाद्यमानेन अल्पत्वात् खग्रासस्य स्थितिः न भवति। उदाहरणे यदि ग्रासमानं छाद्यमानेन अधिकं स्यात् तर्हि खग्रासः भवति इति गोलीयः नियमः वर्तते। यथा उदाहरणे यदि ग्रासमानम् अस्माभिः प्राप्यते, चन्द्रबिम्बमानं प्राप्यते, उभयोः अन्तरेण यत् खग्रासमानम् अस्माभिः लभ्यते, तर्हि यदि छाद्यबिम्बेन अधिकः ग्रासमानः भवति तर्हि छाद्यबिम्बेन ग्रासक्षेत्रम् अतिक्रम्य तावत् आकाशस्यापि किञ्चित् प्रदेशविशिष्टं ग्रस्तं भवति। स्थितिकालसाधनविषये च प्रोक्तं वर्तते यद् भूभाबिम्बं बिम्बमानम् अपेक्षितं, चन्द्रबिम्बमानम् अपेक्षितं, शरमानम् अपेक्षितम्। एतेषां त्रयाणां भूभा चन्द्रशरादिमानानां योगविधानेन तयोः योगस्य गुणनफलस्य मूलं करणेन तस्य षष्ठांशः ततः विशोधनेन यच्छेषं प्राप्यते तत् इमे चन्द्रबिम्बेन विभक्तं लब्धिः अस्माभिः स्थितिकालः प्राप्यते। वस्तुतः स्थितिकालस्य ज्ञानं महत्त्वपूर्णं भवति। भूमित्राणि ग्रहणं मुख्यतया चतुर्विधं भवति, परन्तु चतुर्विधेषु ग्रहणेषु सर्वदा प्रायः सर्वग्रहणं न भवति, यतोहि सर्वग्रहणस्य स्थितिः सर्वदा आकाशे न भवितुमर्हति। अतः कदाचित् ग्रहणस्य ये पञ्च अवयवाः स्पर्शरूपाः, स्पर्शः प्रथम अवयवः वर्तते स्पर्शः, द्वितीय अवयवः वर्तते सम्मीलनं, तृतीयः अवयवः मध्यग्रहणं, चतुर्थः अवयवः उन्मीलनं, पञ्चमः अवयवः मोक्षः, एतेषां सर्वेषां विषयाणां पञ्चभेदानां पञ्च अवयवानां निष्पत्तिः केवलं सर्वग्रहणे एव भवितुमर्हति। खण्डग्रहणे तु सम्मीलनोन्मीलनयोः स्थितिः न भवति, अतः विमर्दस्य उत्पत्तिः सर्वदा भवितुं नार्हति। परन्तु स्पर्शकालात् मोक्षकालपर्यन्तस्य अर्थात् सम्पूर्णस्य ग्रहणकालस्य संज्ञा स्थितिकालः वर्तते इति कृत्वा भवद्भिः क्षेत्रे द्रष्टुं शक्यते। प्रथमे प्रकल्पे क्रान्तिवृत्ते सूर्यस्य बिम्बम् अस्ति, किञ्च विमण्डले चन्द्रस्य बिम्बम् अस्ति, उभयत्र उभयोः अन्तरं वर्तते, अतः क्रान्तिचन्द्रविमण्डलयोः अन्तरत्वात् ग्रहणस्य सम्भावना न भवति। द्वितीयक्षेत्रे सूर्यबिम्बे चन्द्रबिम्बस्य किञ्चित् निवेशनं जातम्, अतः आंशिकस्य खण्डग्रहणस्य सम्भावना तत्र उत्पद्यते। तृतीये क्षेत्रे सम्पूर्णं बिम्बमेव तस्मिन् बिम्बे प्रविष्टम् अस्ति, अतः
खग्रासः सर्वग्रहणम् अस्माभिः वक्तुं शक्यते। यदि च विपरीतरीत्या इयं भवति, यदि छाद्यबिम्बस्य मानम् अधिकं भवति, छादकबिम्बस्य मानं तदोपि अधिकं वर्तते, तर्हि इयं स्थितिः खग्रासग्रहणस्य भवति इति भवद्भिः ज्ञातुं शक्यते। अस्मिन् क्षेत्रे क्रान्तिवृत्ते सूर्यस्य भूभायाः वा केन्द्रं, चन्द्रविमण्डले चन्द्रकेन्द्रं, भूभाव्यासार्थं चन्द्रशरादिकं ज्ञातुं शक्यते। अस्मिन् क्षेत्रे एकं क्रान्तिवृत्तं, तदनन्तरं चन्द्रविमण्डलं, कदम्बप्रोतवृत्तं, क्रान्तिवृत्ते सूर्यस्य भूभायाः वा केन्द्रं, चन्द्रविमण्डले चन्द्रस्य केन्द्रं, भूभाव्यासार्धं चन्द्रव्यासार्धं चन्द्रशरादिकं वर्तते। एते सर्वेपि अवयवाः अस्माकं कृते ग्रहणसाधने महत्त्वपूर्णाः वर्तन्ते। अत्र अस्माभिः आदौ छाद्यछादकयोः बिम्बार्धयोगः कर्तव्यः। सूर्यग्रहणे सूर्यचन्द्रयोः, चन्द्रग्रहणे चन्द्रभूभयोः बिम्बार्धयोगः कर्तव्यः। तदनन्तरं तन्मानस्य तुल्यचन्द्रशरमानस्य तुल्ययोगार्थात् तुल्याधिकत्वात् ग्रहणाभावः सिद्ध्यति। परञ्च तदग्रिमस्थितिषु छाद्यछादकबिम्बयोः केन्द्रान्तरूपशरस्य बिम्बमानयोगार्थात् अल्पत्वात् स्पष्टतया ग्रासः दृश्यते। यथा क्षेत्रेऽस्मिन् भूनतुल्यं भूभाव्यासार्धं भवति, चौगतुल्यं चन्द्रव्यासार्धं वर्तते, भू च स्पर्शविशेषतुल्यं चन्द्रशरः वर्तते। अतः छाद्यमानात् छादकयोः बिम्बार्धयोगः यदि विशोध्यते, तदानीम् अस्माभिः सरलतया ग्रासमानं प्राप्यते। वस्तुतः अभीष्टकाले यदि ग्रासमानं भवति तद् इष्टकाले ग्रास एव भवति। अस्य आनयनं स्थित्यर्धेन कालेन एव भवितुमर्हति। जानन्ति भवन्तः ग्रहणे स्पर्शकालात् मोक्षं यावत् कालः स्थितिसंज्ञकः, अत्रापि स्पर्शकालात् मध्यग्रहणं यावत् स्पार्शिकस्थित्यर्थः, मध्यग्रहणात् मोक्षं यावच्च मोक्षिकस्थित्यर्थः। एवमेव सम्मीलनात् मध्यं यावत् स्पार्शिको, मध्यग्रहणात् उन्मिन्नं यावच्च मोक्षिको विमर्दः मर्दः वा भवति। परन्तु एतेषां सम्मीलनान् मीलनविषयाणाम् उत्पत्तिः केवलं सर्वग्रहणे भवति। खण्डग्रहणे तु सम्मीलनस्य अवसरः एव न समायाति, उन्मीलनस्य च अवसरोऽपि न समायाति। किञ्च इष्टकालिग्रासानयने अभीष्टकालिकछादकबिम्बकेन्द्रशराग्रयोश्चान्तरं छादकमार्गखण्डम् इष्टोनस्थितिखण्डरूपभुजसंज्ञकः भवति। अत्र भुज इष्टोनस्थित्यर्थरूपः घट्यादिकः भवति। अतः एतासाम् इष्टोनस्थित्यर्थघटीनां कलाकरणार्थम् अस्माभिः अनुपातः क्रियते। यदि घटीषष्ट्या चन्द्रार्कयोः भुक्त्यन्तरकलाः लभ्यन्ते, तदा इष्टोनस्थित्यर्थेन किमिति इत्यादिना अत्र त्रैराशिक अनुपातः विधीयते। यत् षष्टिघटीषु गत्यन्तरकलाः लभ्यन्ते, तर्हि इष्टोनस्थित्यर्थघटीषु काः इति भुजकलाः प्राप्यन्ते। अत्र पुनश्च अभीष्टकालिकः याम्योत्तरशरः कोटिः एतयोः भुजकोट्योः वर्गयोगपदं कर्णः, एष कर्णः यावत् माणिक्यार्धात् ऊनः भवति तावदेव छादकबिम्बं छाद्यबिम्बे प्रविशति, अतः तावान् एव इष्टकाले ग्रासः इति गोलीयसिद्धान्तः वर्तते। यथोक्तं सिद्धान्तशिरोमणौ आचार्यभास्करेण स्पर्शाग्रतः स्पार्शिकमिष्टमुक्तं प्राङ्मोक्षतो मोक्षिकमत्र पूर्वैः विष्टेन निघ्नाः स्थितिखण्डकेन भुक्त्यन्तरांशाः भुज इष्टकाले। एवं विमरदार्ध हताः पृथक्ते सम्मीलनोन्मीलनयोर्भुजौ स्तः, कोटिश्च तत्कालशरोऽथ कोटिः दोर्वर्गयोगस्य पदं श्रुतिः स्यात्। माणिक्यखण्डं श्रुतिवर्जितं ग्रासप्रमाणं भवति इष्टकाले। अतः इष्टकाले ग्रासस्य मूलश्लोकः गृहलाघवे एवं प्रकारेण वर्तते। पिहितहतेष्टं स्थितिहृतं तत् सचरणभूयुक् ग्रसनमभीष्टम्। सरलेन सुपद्येन आचार्यगृहलाघवेन गृहलाघवकारेण इयं रीतिः प्रदत्ता वर्तते। अतः
पिहित हतेष्टम स्थिति विहृतम तत् अभिष्टम सचरण भूयुक ग्रसनम भवति। अर्थात मध्य पर्व कालिक ग्रासिष्ट कालयोः गुणनम अस्माभिः पिहित हतेष्टम इत्यस्य अर्थः स्थिति विहितम इत्युक्ते स्थितेः अस्माभिः भागकरणेन यन्मानं समायाति तस्य मानस्य स्थितिकालभक्तं सचरणभूयुक इति कृत्वा सपादैकयुक्तम् अभीष्टम् इष्टकालसम्बन्धिनं ग्रसनं ग्रासमानं अङ्गुलादिकं ग्रासमानं भवति। यदि चेत् स्पर्शमध्यकालयोः मोक्षमध्यकालयोः वा मध्ये इष्टग्रासजिज्ञासा स्यात् तदा स्थितिघटया गतग्रासमानं लभ्यते तदा इष्टघट्या किमिति अनुपातेन अभीष्टग्रासमानम् अस्माभिः ज्ञातुं शक्यते। किन्तु अत्र अनुपातजन्यस्थूलत्वम् अवलोक्य तारतम्यात् ग्रंथकृता सपादैकघटिः योजिता वर्तते। ग्रहणे ग्रासस्य साधनं महत्वपूर्णं वर्तते। सूर्यसिद्धान्ते ग्राससाधनं किञ्चित् स्थूलतरं दृश्यते यतोहि ग्रासस्य साधनाय यत्रैराशिकानुपातः विधत्तः वर्तते तत्र समानगत्या वृद्धिः समानगत्या वा ह्रासः अस्माभिः कल्प्यते। सा रीतिः गणितीयरीत्या समीचीना न वर्तते यतोहि चापस्य अंशस्य कश्चन सम्बन्धः भवति परन्तु तस्य वृद्धिः ह्रासश्च समानेन अंशेन भवितुं नार्हति। अतः गोलीय अवयवेषु यदि ग्रहणप्रसङ्गस्य चर्चा क्रियते तर्हि ग्रहणप्रसङ्गावसरे तत्र समाधानं कर्तुं न शक्यते यतोहि यथा यथा अंशस्य वृद्धिः भवति तथा तथा चापस्य वृद्धिः न भवितुम् अर्हति। अत एव ज्याचापयोः परस्परसम्बन्धस्य वैलक्षण्यात् इयं रीतिः काचित् स्थूला वर्तते। अत एव ग्राससाधने ग्रहलाघवकारेणापि सैव वृद्धिः कल्पिता इति कृत्वा तत्रापि किञ्चित् स्थौल्यं वर्तते परन्तु यादृशेन सौकर्येण ग्रहलाघवरीत्या ग्रासस्य स्थितिकालस्य वा ज्ञानं कर्तुं शक्यते तावन्मितस्य सरलपद्धतेः ज्ञानम् अस्माकं पार्श्वे सम्प्रति नास्ति। ग्रहलाघवम् आश्रित्यैव परवर्तिभिः आचार्यैः करणपरम्परायाः पल्लवनं पोषणं च विहितं तस्यां परम्परायाम् अग्रे केतकी ग्रहगणितेपि ग्रहणस्य एतानि मानानि सङ्गृह्य ततः चन्द्रग्रहणस्य सूर्यग्रहणस्य वा साधनं कर्तुं शक्यते। परन्तु स्थितिकालविषये स्पर्शकालात् मोक्षकालपर्यन्तम् एव स्थितिकालः भवति अतः तिथ्यन्ते मध्यग्रहणं भवति इति नियमात् तिथ्यन्तात् यावन्मिताः घट्याः प्राग्ग्रहणस्य आरम्भः जातः यावन्मिति घट्पर्यन्तं च पश्चात् ग्रहणं भविष्यति। उभयोः घट्योः गणनां विगणय्य अस्माभिः मध्यकालस्य ज्ञानं कर्तुं शक्यते। अत्र इदमपि महत्त्वपूर्णं भवति यत् ग्रहणादीनाम् अवलोकनम् अस्माभिः क्रियते अतः सर्वाणि मानानि सायनप्रसङ्गेन ग्राह्याणि नो चेत् निर्यनिरीत्या ग्रहणस्य साधनं विधीयते चेत् ग्रहणं दृक्तुल्यं न भवति तस्य दर्शनम् अस्माभिः कर्तुं न शक्यते अतः स्थानभेदेन अस्य दर्शनं भवति। किञ्च सूर्यग्रहणापेक्षया चन्द्रग्रहणस्य सारल्यम् अस्ति यत् चन्द्रः स्वयमेव भूभायां प्रविशति सूर्यस्य कक्षा भिन्ना सूर्यस्य चन्द्रस्य कक्षा भिन्ना अतः उभयोः सूर्यचन्द्रयोः भिन्नभिन्नकक्षागतत्वात् तत्र यदा ग्रहणं भवति तर्हि लम्बनत्योः संस्कारः विधीयते परन्तु चन्द्रग्रहणे भूभाचन्द्रयोः प्रविष्टत्वात् तत्र एकस्यामेव कक्षायाम् उभयोः स्थितिः भवति इति कृत्वा इयं समस्या तत्र न समायाति। अतः उभयत्र ग्रहणे किञ्चित् वैशिष्ट्यं साम्यं वैषम्यं च अस्ति इति मनसि सर्वदा ध्येयम्। सारांशतया ग्रासशब्देन माध्याह्नकालिग्रास एव बोध्यः इष्टकालिग्रासानयनम् अस्माभिः प्रसङ्गवशात् पूर्णिमान्तकालिकचन्द्रशरः छाद्यछादकयोः भूभाचन्द्रबिम्बयोः माणिक्यार्धात् विशोध्य लभ्यते तत्तु मध्यमः परन्तु इष्टकालिग्रासः त्रैदाशिकानुपातेन ज्ञातुं शक्यते परन्तु तत् स्थूलं भवति। सैद्धान्तिकदृष्ट्या मध्यकाले पूर्णिमान्ते भूभाचन्द्रबिम्बौ राश्यादिभिस्तुल्यो भवतः
परन्तु तत्र भूभायास्थिति क्रान्तिवृत्ते चन्द्रस्य सौम्यमण्डले क्रान्तिवृत्तात् शरदुल्यान्तरे भवति अतः छाद्यछादयोः निर्णयं विधाय ग्रहणे ग्राह्यग्राहकयोः स्पर्शकालान् मोक्षकालपर्यन्तस्य स्थितिसंज्ञकस्य च ज्ञानं महत्त्वपूर्णं वर्तते इत्येव विविच्य विरम्यते अस्मात् पाठात्। धन्यवादः।